प्रिय भक्तों नमस्कार। दशमी तिथि को देवी अपराजिता की पूजा की जाती है। अपराजिता का अर्थ है जो कभी पराजित नहीं होता। देवासुर संग्राम के दौरान नौ दुर्गाओं ने जब दानवों के संपूर्ण वंश का नाश कर दिया, तब मां दुर्गा अपनी मूल पीठ शक्तियों में से अपनी आदि शक्ति अपराजिता को पूजने के लिए शमी की घास लेकर हिमालय में अंतर्धान हुई। दशमी तिथि को जो कोई भक्त मां अपराजिता की पूजा अर्चना करते हैं, उनकी समस्त मनोकामनाएं पूर्ण होती हैं। इस वीडियो के माध्यम से हम आपको मां अपराजिता का यह पावन स्तोत्र बता रहे हैं। श्रद्धा भाव से श्रवण करें। ओम नमो अपराजितायै। ओम अस्या वैष्णव्याः पराया अजिताया महाविद्यायाः वामदेव बृहस्पति मार्कंडेया ऋषयः गायत्रुष्णिगनुष्टु बृहति छंदांसि लक्ष्मी नृसिंहो देवता। ओम क्लीं श्रीं ह्रीं बीजं हुं शक्ति सकल कामना सिद्ध्यर्थम अपराजिता विद्या मंत्र पाठे विनियोगः। ओम नीलोत्पलदल श्यामां भुजंगाभरणान्वितां शुद्ध स्फटिक संकाशां चंद्रकोटि निभाननां शंखचक्रधरां देवी वैष्णवीं अपराजितां बालेन्दुशेखरां देवीं वरदा भयदायिनीं नमस्कृत्य पपाठेनां मार्कंडेयो महातपाः। मार्कंडेय उवाच शृणुष्वं मुनयः सर्वे सर्वकामार्थसिद्धिदां असिद्धसाधनीं देवीं वैष्णवीमपराजितां विष्णोरियमनुप्रोक्तां सर्वकामफलप्रदां सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धेर् विष्णोः परमवल्लभा नानया सदृशं किंचिद दुष्टानां नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता पठनीया प्रशस्ता वा साक्षात् सत्त्वगुणाश्रया। ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि यवयामपराजितां या शक्तिर्मामकी वत्स रजो गुणमयी मता सर्वसत्त्वमयी साक्षात् सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता सर्वकामद्युदा वत्स शृणुष्वेतां ब्रवीमिति। यस्याः प्रणश्यते पुष्पं गर्भो वा पतते यदि म्रियते बालको यस्याः काकवन्द्या च या भवेत् धारयेद्या इमां विद्या मेतैर्दोषैर्न लिप्यते गर्भिणी जीववत्सा शात्पुत्रिणी शान्न संशयः भोर्जपत्रे त्विमां विद्यां लिखित्वा गन्धचन्दने एतैर्दोषैर्न लिप्येत सुभगा पुत्रिणी भवेत् रणे राजकुले द्योते नित्यं तस्य जयो भवेत् शस्त्रमुवारयते ह्येषा समरे काण्डदारुणे गुल्मशूलाक्षिरोगाणां क्षिप्रं नाश्यति च व्यथां शिरोरोगज्वराणां न नाशिनी सर्वदेहिनां इत्येषा कथिता विद्या अभयाख्या पराजिता एतस्याः स्मृतिमात्रेण भयं क्वापि न जायते नोपसर्गा न रोगाश्च न योधा नापि तास्कराः न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः यक्षराक्षसवेताला न शाकिन्यो न च ग्रहाः अग्नेर्भयं न वाताश्च न शूद्रान्न वैविषात् कार्माणं वा शत्रुकृतं वशीकरणमेव च उच्चाटनं स्तम्भनं च विद्वेषणमथापि वा न किञ्चित् प्रभवेत् तत्र यत्रैषा वर्तते भयां पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशे वा वर्तते ह्यभयः पुमान् हृदये विन्यसेदेतां ध्यायेद्देवीं चतुर्भुजां रक्तमाल्याम्बरधरां पद्मरागसमप्रभां पाशाङ्कुशाभयवरैर लङ्कृता सुविग्रहां साधकेभ्यः प्रयच्छन्तीं मन्त्रवर्णामृतान्यपि नातः परतरं किञ्चिद् वशीकरणमनुत्तमं रक्षणं पावनं चापि नात्र कार्याविचारणां प्रातः कुमारिकाः पूज्याः खाद्यैराभरणैरपि तदिदं वाचनीयं स्यात् तत्प्रीत्या प्रीयते तु माम्। ओम अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सर्वदुष्टप्रशमनीं सर्वशत्रुक्षयङ्करीं
दारिद्र्य दुःख शमनीं दौर्भाग्य व्याधिनाशिनीं भूत प्रेत पिशाचानां यक्ष गंधर्व रक्षसां डाकिनी शाकिनी स्कंद कूष्मांडानां च नाशिनीं महारौद्रीं महाशक्तिं सद्यः प्रत्ययकारिणीं गोपनीयं प्रयतनेन सर्वस्वं पार्वतीपतेः तामहं ते प्रवक्ष्यामि सावधानमनः शृणु। एकाह्निकं द्व्यह्निकं चतुर्थिकार्धमासिकं द्वैमासिकं त्रैमासिकं तथा चतुर्मासिकं पांचमासिकं षण्मासिकं वातिकपैत्तिकज्वरं श्लेष्पिकं सात्रिपातिकं तथैव सततज्वरं मुहूर्तैकं पैत्तिकं शीतज्वरं विषमज्वरं द्व्यह्निकं त्र्यह्निकं चैव ज्वरमेकाह्निकं तथा क्षिप्रं नाशयेते नित्यं स्मरणादपराजिता। यतैवागतं पापं तत्रैव प्रतिगच्छतु। अमोघेशा महाविद्या वैष्णवे चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठता सदा। एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा त्रिषु लोकेषु विद्यते। तमोगुणमयी साक्ष्य द्रौद्री शक्तिरियं मता कृतान्तोऽपि यतो भीतः पादमूले व्यवस्थितः मूलाधारेण सेदेतां रात्रावेनं च संस्मरेत्। नीलजीमूतसङ्काशां तडितकपिलकेशिकाम् उद्यदादित्यसङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतीं व्याघ्रचर्मपरिधानां किङ्किणीजालमण्डितां धावन्तीं गगनस्यान्तः पादुकाहितपादकां दष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्यात्तवक्त्रां ललज्जिह्वां भ्रिकुटीकुटिलालकां स्वभक्तद्वेषिणां रक्तं पिबन्तीं पानपात्रतः सप्तधातून् शोषयन्तीं क्रूरदृष्ट्या विलोकनात् त्रिशूलेन च तज्जिह्वां कीलयन्तीं मुहुर्मुहुः पाशेन बद्ध्वा तं साध मानवन्तीं तदन्तिके। अर्धरात्रस्य समये देवीं ध्यायेन महाबलां यस्य वदेन्नाम जपेन मन्त्रं निशान्तके तस्य तथावस्थां कुरुते सापि योगिनी। ओं बले महाबले असिद्धदा साधनी स्वागेति अमोघां पठत् सिद्धां श्रीवैष्णवीं दुःस्वप्ने दुरारिष्टे च दुर्निमित्ते तथैव च व्यवहारे भवेत् सिद्धिः पठेद् विघ्नोपशान्तये। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दुक्षरहीनमीडितं तदस्तु सम्पूर्णतमं प्रयान्तु मे सङ्कल्पसिद्धिस्तु सदैव जायतां। तव तत्त्वं न जानामि कीदृशासि महेश्वरी यादृशासि महादेवी तादृशायै नमो नमः। श्री शिवरक्षा स्तोत्र। श्री गणेशाय नमः। विनियोगः। ओम अस्य श्री शिवरक्षा स्तोत्र मंत्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः। श्री सदाशिव प्रीत्यर्थं शिवरक्षा स्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां श्रुतिकंधरः। श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः। भुजौ भूभार संहरता करौ पातु पिनाकदृक्। हृदयं शंकरः पातु जठरं गिरिजापतिः। नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः। सक्थिनी पातु दीनार्तं शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः।
एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभरति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। ॐ नमो अपराजितायै। ॐ अस्या वैष्णव्याः पराया अजिताया महाविद्यायाः वामदेव बृहस्पति मार्कण्डेया ऋषयः गायत्रुष्णिगनुष्टु बृहति छन्दांसि लक्ष्मी नृसिंहो देवता। ओं क्लीं श्रीं ह्रीं बीजं हुं शक्तिः सकलकामना सिद्ध्यर्थम् अपराजिता विद्या मंत्रपाठे विनियोगः। ओं नीलोत्पलदलश्यामां भुजंगाभरणान्वितां शुद्धस्फटिकसङ्काशां चन्द्रकोटिनिभाननां शङ्खचक्रधरां देवी वैष्णवीमपराजितां बालेन्दुशेखरां देवीं वरदा भयदायिनीं नमस्कृत्य पपाठेनां मार्कण्डेयो महातपाः। मार्कण्डेय उवाच शृणुष्वं मुनयः सर्वे सर्वकामार्थसिद्धिदाम् असिद्धसाधनीं देवीं वैष्णवीमपराजितां विष्णोरियमनुप्रोक्तां सर्वकामफलप्रदां सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धेर्विष्णोः परमवल्लभा नानया सदृशं किञ्चिद् दुष्टानां नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता पठनीया प्रशस्ता वा साक्षात् सत्त्वगुणाश्रया। ओं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि यवयामपराजितां या शक्तिर्मामकी वत्स रजोगुणमयी मतां सर्वसत्त्वमयी साक्षात् सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता सर्वकामद्युदा वत्स शृणुष्वेतां ब्रवीमिति। यस्याः प्रणश्यते पुष्पं गर्भो वा पतते यदि म्रियते बालको यस्याः काकवन्द्या च या भवेत् धारयेद्या इमां विद्या मेतैर्दोषैर्न लिप्यते। गर्भिणी जीववत्सा शात्पुत्रिणी शान्न संशयः भोर्जपत्रे त्विमां विद्यां लिखित्वा गन्धचन्दने एतैर्दोषैर्न लिप्येत सुभगा पुत्रिणी भवेत्। रणे राजकुले द्योते नित्यं तस्य जयो भवेत्। शस्त्रमुवारयते ह्येषा समरे काण्डदारुणे गुल्मशूलाक्षिरोगाणां क्षिप्रं नाश्यति च व्यथां शिरोरोगज्वराणां न नाशिनी सर्वदेहिनां इत्येषा कथिता विद्या अभयाख्या पराजिता। एतस्याः स्मृतिमात्रेण भयं क्वापि न जायते नोपसर्गा न रोगाश्च न योधा नापि तास्कराः न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः यक्षराक्षसवेताला न शाकिन्यो न च ग्रहाः अग्नेर्भयं न वाताश्च न शूद्रान्न वै विषात् कार्माणं वा शत्रुकृतं वशीकरणमेव च उच्चाटनं स्तम्भनं च विद्वेषणमथापि वा न किञ्चित् प्रभवेत् तत्र यत्रैषा वर्तते भयां पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशे वा वर्तते ह्यभयः पुमान् हृदये विन्यसेदेतां ध्यायेद्देवीं चतुर्भुजां रक्तमाल्याम्बरधरां पद्मरागसमप्रभां पाशाङ्कुशाभयवरैर लङ्कृता सुविग्रहां साधकेभ्यः प्रयच्छन्तीं मन्त्रवर्णामृतान्यपि नातः परतरं किञ्चिद् वशीकरणमनुत्तमं रक्षणं पावनं चापि नात्र कार्याविचारणां प्रातः कुमारिकाः पूज्याः खाद्यैराभरणैरपि तदिदं वाचनीयं स्यात् तत्प्रीत्या प्रीयते तु माम्। ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सर्वदुष्टप्रशमनीं सर्वशत्रुक्षयङ्करीं
दारिद्र्य दुःख शमनीं दौर्भाग्य व्याधिनाशिनीं भूत प्रेत पिशाचानां यक्ष गंधर्व रक्षसां डाकिनी शाकिनी स्कंद कूष्मांडानां च नाशिनीं महारौद्रीं महाशक्तिं सद्यः प्रत्ययकारिणीं गोपनीयं प्रयतनेन सर्वस्वं पार्वतीपतेः तामहं ते प्रवक्ष्यामि सावधानमनः शृणु। एकाह्निकं द्व्यह्निकं चतुर्थिकार्धमासिकं द्वैमासिकं त्रैमासिकं तथा चतुर्मासिकं पांचमासिकं षण्मासिकं वातिकपैत्तिकज्वरं श्लेष्पिकं सात्रिपातिकं तथैव सततज्वरं मुहूर्तैकं पैत्तिकं शीतज्वरं विषमज्वरं द्व्यह्निकं त्र्यह्निकं चैव ज्वरमेकाह्निकं तथा क्षिप्रं नाशयेते नित्यं स्मरणादपराजिता। यतैवागतं पापं तत्रैव प्रतिगच्छतु। अमोघेशा महाविद्या वैष्णवे चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठता सदा। एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा त्रिषु लोकेषु विद्यते। तमोगुणमयी साक्ष्य द्रौद्री शक्तिरियं मता कृतान्तोऽपि यतो भीतः पादमूले व्यवस्थितः मूलाधारे न्यसेदेतां रात्रावेनं च संस्मरेत्। नीलजीमूतसङ्काशां तडितकपिलकेशिकाम् उद्यदादित्यसङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतीं व्याघ्रचर्मपरिधानां किङ्किणीजालमण्डितां धावन्तीं गगनस्यान्तः पादुकाहितपादकां दष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्यात्तवक्त्रां ललज्जिह्वां भ्रिकुटीकुटिलालकां स्वभक्तद्वेषिणां रक्तं पिबन्तीं पानपात्रतः सप्तधातून् शोषयन्तीं क्रूरदृष्ट्या विलोकनात् त्रिशूलेन च तज्जिह्वां कीलयन्तीं मुहुर्मुहुः पाशेन बद्ध्वा तं साध मानवन्तीं तदन्तिके। अर्धरात्रस्य समये देवीं ध्यायेन महाबलां यस्य अस्य वदेन्नाम जपेन मन्त्रं निशान्तके तस्य तस्य तथावस्थां कुरुते सापि योगिनी। ओं बले महाबले असिद्धदा साधनी स्वागेति अमोघां पठत् सिद्धां श्रीवैष्णवीं दुःस्वप्ने दुरारिष्टे च दुर्निमित्ते तथैव च व्यवहारे भवेत् सिद्धि पठेद् विघ्नोपशान्तये। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दुक्षरहीनमीडितं तदस्तु सम्पूर्णतमं प्रयान्तु मे सङ्कल्पसिद्धिस्तु सदैव जायतां। तव तत्त्वं न जानामि कीदृशासि महेश्वरी यादृशासि महादेवी तादृशायै नमो नमः। श्री शिवरक्षा स्तोत्र। श्री गणेशाय नमः। विनियोगः। ओम अस्य श्री शिवरक्षा स्तोत्र मंत्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः। श्री सदाशिव प्रीत्यर्थं शिवरक्षा स्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां श्रुतिकंधरः। श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः। भुजौ भूभार संहर्ता करौ पातु पिनाकदृक्। हृदयं शंकरः पातु जठरं गिरिजापतिः। नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः। सक्थिनी पातु दीनार्तं शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः।
एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभरति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। ॐ नमो अपराजितायै। ॐ अस्या वैष्णव्याः पराया अजिताया महाविद्यायाः वामदेव बृहस्पति मार्कण्डेया ऋषयः गायत्रुष्णिगनुष्टु बृहति छन्दांसि लक्ष्मी नृसिंहो देवता। ओम क्लीं श्रीं ह्रीं बीजं हुं शक्तिः सकलकामना सिद्ध्यर्थम अपराजिता विद्या मंत्रपाठे विनियोगः। ओम नीलोत्पलदलश्यामां भुजंगाभरणान्वितां शुद्धस्फटिकसङ्काशां चन्द्रकोटिनिभाननां शङ्खचक्रधरां देवी वैष्णवीमपराजितां बालेन्दुशेखरां देवीं वरदा भयदायिनीं नमस्कृत्य पपाठेनां मार्कण्डेयो महातपाः। मार्कण्डेय उवाच शृणुष्वं मुनयः सर्वे सर्वकामार्थसिद्धिदाम् असिद्धसाधनीं देवीं वैष्णवीमपराजितां विष्णोरियमनुप्रोक्तां सर्वकामफलप्रदां सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धेर्विष्णोः परमवल्लभा नानया सदृशं किंचिद दुष्टानां नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता पठनीया प्रशस्ता वा साक्षात् सत्त्वगुणाश्रया। ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि यवयामपराजितां या शक्तिर्मामकी वत्स रजोगुणमयी मतां सर्वसत्त्वमयी साक्षात् सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता सर्वकामद्युदा वत्स शृणुष्वेतां ब्रवीमिति। यस्याः प्रणश्यते पुष्पं गर्भो वा पतते यदि म्रियते बालको यस्याः काकवन्द्या च या भवेत् धारयेद्या इमां विद्या मेतैर्दोषैर्न लिप्यते। गर्भिणी जीववत्सा शात्पुत्रिणी शान्न संशयः भोर्जपत्रे त्विमां विद्यां लिखित्वा गन्धचन्दने एतैर्दोषैर्न लिप्येत सुभगा पुत्रिणी भवेत्। रणे राजकुले द्योते नित्यं तस्य जयो भवेत् शस्त्रमुवारयते ह्येषा समरे काण्डदारुणे गुल्मशूलाक्षिरोगाणां क्षिप्रं नाश्यति च व्यथां शिरोरोगज्वराणां न नाशिनी सर्वदेहिनाम् इत्येषा कथिता विद्या अभयाख्या पराजिता। एतस्याः स्मृतिमात्रेण भयं क्वापि न जायते नोपसर्गा न रोगाश्च न योधा नापि तास्कराः न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः यक्षराक्षसवेताला न शाकिन्यो न च ग्रहाः अग्नेर्भयं न वाताश्च न शूद्रान्न वैविषात् कार्माणं वा शत्रुकृतं वशीकरणमेव च उच्चाटनं स्तम्भनं च विद्वेषणमथापि वा न किञ्चित् प्रभवेत् तत्र यत्रैषा वर्तते भयां पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशे वा वर्तते ह्यभयः पुमान् हृदये विन्यसेदेतां ध्यायेद्देवीं चतुर्भुजां रक्तमाल्याम्बरधरां पद्मरागसमप्रभां पाशाङ्कुशाभयवरैरलङ्कृता सुविग्रहां साधकेभ्यः प्रयच्छन्तीं मन्त्रवर्णामृतान्यपि नातः परतरं किञ्चिद् वशीकरणमनुत्तमं रक्षणं पावनं चापि नात्र कार्याविचारणां प्रातः कुमारिकाः पूज्याः खाद्यैराभरणैरपि तदिदं वाचनीयं स्यात् तत्प्रीत्या प्रीयते तु माम्। ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सर्वदुष्टप्रशमनीं सर्वशत्रुक्षयङ्करीं
दारिद्र्य दुःख शमनीं दौर्भाग्य व्याधिनाशिनीं भूत प्रेत पिशाचानां यक्ष गंधर्व रक्षसां डाकिनी शाकिनी स्कंद कूष्मांडानां च नाशिनीं महारौद्रीं महाशक्तिं सद्यः प्रत्ययकारिणीं गोपनीयं प्रयतनेन सर्वस्वं पार्वतीपतेः तामहं ते प्रवक्ष्यामि सावधानमनः शृणु। एकाह्निकं द्व्यह्निकं चतुर्थिकार्धमासिकं द्वैमासिकं त्रैमासिकं तथा चतुर्मासिकं पांचमासिकं षण्मासिकं वातिकपैत्तिकज्वरं श्लेष्मिकं सात्रिपातिकं तथैव सततज्वरं मुहूर्तैकं पैत्तिकं शीतज्वरं विषमज्वरं द्व्यह्निकं त्र्यह्निकं चैव ज्वरमेकाह्निकं तथा क्षिप्रं नाशयेते नित्यं स्मरणादपराजिता। यतैवागतं पापं तत्रैव प्रतिगच्छतु। अमोघेशा महाविद्या वैष्णवे चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठता सदा। एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा त्रिषु लोकेषु विद्यते। तमोगुणमयी साक्ष्य द्रौद्री शक्तिरियं मता कृतान्तोऽपि यतो भीतः पादमूले व्यवस्थितः मूलाधारेण सेदेतां रात्रावेनं च संस्मरेत्। नीलजीमूतसङ्काशां तडितकपिलकेशिकाम् उद्यदादित्यसङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतीं व्याघ्रचर्मपरिधानां किङ्किणीजालमण्डितां धावन्तीं गगनस्यान्तः पादुकाहितपादकां दष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्यात्तवक्त्रां ललज्जिह्वां भ्रिकुटीकुटिलालकां स्वभक्तद्वेषिणां रक्तं पिबन्तीं पानपात्रतः सप्तधातून् शोषयन्तीं क्रूरदृष्ट्या विलोकनात् त्रिशूलेन च तज्जिह्वां कीलयन्तीं मुहुर्मुहुः पाशेन बद्ध्वा तं साध मानवन्तीं तदन्तिके। अर्धरात्रस्य समये देवीं ध्यायेन महाबलां यस्य वदेन्नाम जपेन मन्त्रं निशान्तके तस्य तथावस्थां कुरुते सापि योगिनी। ओं बले महाबले असिद्धदा साधनी स्वागेति अमोघां पठसिद्धां श्रीवैष्णवीं दुः स्वप्ने दुरारिष्टे च दुर्निमित्ते तथैव च व्यवहारे भवेत् सिद्धि पठेद् विघ्नोपशान्तये। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दुक्षरहीनमीडितं तदस्तु सम्पूर्णतमं प्रयान्तु मे सङ्कल्पसिद्धिस्तु सदैव जायतां। तव तत्त्वं न जानामि कीदृशासि महेश्वरी यादृशासि महादेवी तादृशायै नमो नमः। श्री शिवरक्षा स्तोत्र। श्री गणेशाय नमः। विनियोगः। ओम अस्य श्री शिवरक्षा स्तोत्र मंत्रस्य याज्ञवल्क ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः। श्री सदाशिव प्रीत्यर्थं शिवरक्षा स्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां श्रुतिकंधरः। श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः। भुजौ भूभार संहर्ता करौ पातु पिनाकदृक्। हृदयं शंकरः पातु जठरं गिरिजापतिः। नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वांगानि सदाशिवः।
एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभरति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। ॐ नमो अपराजितायै। ॐ अस्या वैष्णव्याः पराया अजिताया महाविद्यायाः वामदेव बृहस्पति मार्कण्डेया ऋषयः गायत्रुष्णिगनुष्टु बृहति छन्दांसि लक्ष्मी नृसिंहो देवता। ओम क्लीं श्रीं ह्रीं बीजं हुं शक्तिः सकलकामना सिद्ध्यर्थम् अपराजिता विद्या मंत्रपाठे विनियोगः। ओम नीलोत्पलदलश्यामां भुजंगाभरणान्वितां शुद्धस्फटिकसङ्काशां चन्द्रकोटिनिभाननां शङ्खचक्रधरां देवी वैष्णवीमपराजितां बालेन्दुशेखरां देवीं वरदा भयदायिनीं नमस्कृत्य पपाठेनां मार्कण्डेयो महातपाः। मार्कण्डेय उवाच शृणुष्वं मुनयः सर्वे सर्वकामार्थसिद्धिदाम् असिद्धसाधनीं देवीं वैष्णवीमपराजितां विष्णोरियमनुप्रोक्तां सर्वकामफलप्रदां सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धेर्विष्णोः परमवल्लभा नानया सदृशं किंचिद दुष्टानां नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता पठनीया प्रशस्ता वा साक्षात् सत्त्वगुणाश्रया। ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि यवयामपराजितां या शक्तिर्मामकी वत्स रजो गुणमयी मता सर्वसत्त्वमयी साक्षात् सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता सर्वकामद्युदा वत्स शृणुष्वेतां ब्रवीमिति। यस्याः प्रणश्यते पुष्पं गर्भो वा पतते यदि म्रियते बालको यस्याः काकवन्द्या च या भवेत् धारयेद्या इमां विद्या मेतैर्दोषैर्न लिप्यते। गर्भिणी जीववत्सा शात्पुत्रिणी श्यान्न संशयः भोर्जपत्रे त्विमां विद्यां लिखित्वा गन्धचन्दने एतैर्दोषैर्न लिप्येत सुभगा पुत्रिणी भवेत्। रणे राजकुले द्योते नित्यं तस्य जयो भवेत् शस्त्रं वारयते ह्येषा समरे काण्डदारुणे गुल्मशूलाक्षिरोगाणां क्षिप्रं नाश्यति च व्यथां शिरोरोगज्वराणां न नाशिनी सर्वदेहिनाम् इत्येषा कथिता विद्या अभयाख्या पराजिता। एतस्याः स्मृतिमात्रेण भयं क्वापि न जायते नोपसर्गा न रोगाश्च न योधा नापि तास्कराः न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः यक्षराक्षसवेताला न शाकिन्यो न च ग्रहाः अग्नेर्भयं न वाताश्च न शूद्रान्न वैविशात् कार्माणं वा शत्रुकृतं वशीकरणमेव च उच्चाटनं स्तम्भनं च विद्वेषणमथापि वा न किञ्चित् प्रभवेत् तत्र यत्रैषा वर्तते भयां पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशे वा वर्तते ह्यभयः पुमान् हृदये विन्यसेदेतां ध्यायेद्देवीं चतुर्भुजां रक्तमाल्याम्बरधरां पद्मरागसमप्रभां पाशाङ्कुशा भयवरैरलङ्कृता सुविग्रहां साधकेभ्यः प्रयच्छन्तीं मन्त्रवर्णामृतान्यपि नातः परतरं किञ्चिद् वशीकरणमनुत्तमं रक्षणं पावनं चापि नात्र कार्या विचारणा। प्रातः कुमारिकाः पूज्याः खाद्यैराभरणैरपि तदिदं वाचनीयं स्यात् तत्प्रीत्या प्रीयते तु माम्। ओम अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सर्वदुष्टप्रशमनीं सर्वशत्रुक्षयङ्करीं
दारिद्र्यदुःखशमनीं दौर्भाग्यव्याधिनाशिनीं भूतप्रेतपिशाचानां यक्षगन्धर्वरक्षसां डाकिनी शाकिनी स्कन्द कूष्माण्डानां च नाशिनीं महारौद्रीं महाशक्तिं सद्यः प्रत्ययकारिणीं गोपनीयं प्रयतनेन सर्वस्वं पार्वतीपतेः तामहं ते प्रवक्ष्यामि सावधानमनः शृणु। एकाह्निकं द्व्यह्निकं चतुर्थिकार्धमासिकं द्वैमासिकं त्रैमासिकं तथा चतुर्मासिकं पाञ्चमासिकं षण्मासिकं वातिकपैत्तिकज्वरं श्लेष्पिकं सात्रिपातिकं तथैव सततज्वरं मुहूर्तैकं पैत्तिकं शीतज्वरं विषमज्वरं द्व्यह्निकं त्र्यह्निकं चैव ज्वरमेकाह्निकं तथा क्षिप्रं नाशयेते नित्यं स्मरणादपराजिता। यतैवागतं पापं तत्रैव प्रतिगच्छतु। अमोघेशा महाविद्या वैष्णवे चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठता सदा। एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा त्रिषु लोकेषु विद्यते। तमोगुणमयी साक्ष्य द्रौद्री शक्तिरियं मता कृतान्तोऽपि यतो भीतः पादमूले व्यवस्थितः मूलाधारे न्यसेदेतां रात्रावेनं च संस्मरेत्। नीलजीमूतसङ्काशां तडितकपिलकेशिकाम् उद्यदादित्यसङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतीं व्याघ्रचर्मपरिधानां किङ्किणीजालमण्डितां धावन्तीं गगनस्यान्तः पादुकाहितपादकां दष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्यात्तवक्त्रां ललज्जिह्वां भ्रिकुटीकुटिलालकां स्वभक्तद्वेषिणां रक्तं पिबन्तीं पानपात्रतः सप्तधातून् शोषयन्तीं क्रूरदृष्ट्या विलोकनात् त्रिशूलेन च तज्जिह्वां कीलयन्तीं मुहुर्मुहुः पाशेन बद्ध्वा तं साध मानवन्तीं तदन्तिके। अर्धरात्रस्य समये देवीं ध्यायेन महाबलां यस्य यस्य वदेन्नाम जपेन मन्त्रं निशान्तके तस्य तस्य तथावस्थां कुरुते सापि योगिनी। ॐ बले महाबले असिद्धदा साधनी स्वागेति अमोघां पठसिद्धां श्रीवैष्णवीं दुः स्वप्ने दुरारिष्टे च दुर्निमित्ते तथैव च व्यवहारे भवेत् सिद्धि पठेद्विघ्नोपशान्तये। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दुक्षरहीनमीडितं तदस्तु सम्पूर्णतमं प्रयान्तु मे सङ्कल्पसिद्धिस्तु सदैव जायतां। तव तत्त्वं न जानामि कीदृशासि महेश्वरी यादृशासि महादेवी तादृशायै नमो नमः। श्री शिवरक्षास्तोत्र। श्री गणेशाय नमः। विनियोगः। ओम अस्य श्री शिवरक्षास्तोत्र मंत्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः। श्री सदाशिव प्रीत्यर्थं शिवरक्षास्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां श्रुतिकंधरः। श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः। भुजौ भूभार संहर्ता करौ पातु पिनाकदृक्। हृदयं शंकरः पातु जठरं गिरिजापतिः। नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः। सक्थिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणा सिंधुः सर्वांगानि सदाशिवः।
एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभरति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। ॐ नमो अपराजितायै। ॐ अस्या वैष्णव्याः पराया अजिताया महाविद्यायाः वामदेव बृहस्पति मार्कण्डेया ऋषयः गायत्रुष्णिगनुष्टु बृहति छन्दांसि लक्ष्मी नृसिंहो देवता। ॐ क्लीं श्रीं ह्रीं बीजं हुं शक्तिः सकलकामना सिद्ध्यर्थम् अपराजिता विद्या मंत्रपाठे विनियोगः। ॐ नीलोत्पलदलश्यामां भुजङ्गाभरणान्वितां शुद्धस्फटिकसङ्काशां चन्द्रकोटिनिभाननां शङ्खचक्रधरां देवी वैष्णवीमपराजितां बालेन्दुशेखरां देवीं वरदा भयदायिनीं नमस्कृत्य पपाठेनां मार्कण्डेयो महातपाः। मार्कण्डेय उवाच शृणुष्वं मुनयः सर्वे सर्वकामार्थसिद्धिदाम् असिद्धसाधनीं देवीं वैष्णवीमपराजितां विष्णोरियमनुप्रोक्तां सर्वकामफलप्रदां सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धेर्विष्णोः परमवल्लभा नानया सदृशं किञ्चिद् दुष्टानां नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता पठनीया प्रशस्ता वा साक्षात् सत्त्वगुणाश्रया। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि यवयामपराजितां या शक्तिर्मामकी वत्स रजोगुणमयी मता सर्वसत्त्वमयी साक्षात् सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता सर्वकामद्युदा वत्स शृणुष्वेतां ब्रवीमिति। यस्याः प्रणश्यते पुष्पं गर्भो वा पतते यदि म्रियते बालको यस्याः काकवन्द्या च या भवेत् धारयेद्या इमां विद्या मेतैर्दोषैर्न लिप्यते। गर्भिणी जीववत्सा शात्पुत्रिणी शान्न संशयः भोर्जपत्रे त्विमां विद्यां लिखित्वा गन्धचन्दने एतैर्दोषैर्न लिप्येत सुभगा पुत्रिणी भवेत्। रणे राजकुले द्योते नित्यं तस्य जयो भवेत् शस्त्रं वारयते ह्येषा समरे काण्डदारुणे गुल्मशूलाक्षिरोगाणां क्षिप्रं नाश्यति च व्यथां शिरोरोगज्वराणां न नाशिनी सर्वदेहिनाम् इत्येषा कथिता विद्या अभयाख्या पराजिता। एतस्याः स्मृतिमात्रेण भयं क्वापि न जायते नोपसर्गा न रोगाश्च न योधा नापि तास्कराः न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः यक्षराक्षसवेताला न शाकिन्यो न च ग्रहाः अग्नेर्भयं न वाताश्च न शूद्रान्न वैविषात् कार्माणं वा शत्रुकृतं वशीकरणमेव च उच्चाटनं स्तम्भनं च विद्वेषणमथापि वा न किञ्चित् प्रभवेत् तत्र यत्रैषा वर्तते भयां पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशे वा वर्तते ह्यभयः पुमान् हृदये विन्यसेदेतां ध्यायेद्देवीं चतुर्भुजां रक्तमाल्याम्बरधरां पद्मरागसमप्रभां पाशाङ्कुशा भयवरैरलङ्कृता सुविग्रहां साधकेभ्यः प्रयच्छन्तीं मन्त्रवर्णामृतान्यपि नातः परतरं किञ्चिद् वशीकरणमनुत्तमं रक्षणं पावनं चापि नात्र कार्या विचारणा प्रातः कुमारिकाः पूज्याः खाद्यैराभरणैरपि तदिदं वाचनीयं स्यात् तत्प्रीत्या प्रीयते तु माम्। ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सर्वदुष्टप्रशमनीं सर्वशत्रुक्षयङ्करीं
दारिद्र्य दुःख शमनीं दौर्भाग्य व्याधिनाशिनीं भूत प्रेत पिशाचानां यक्ष गंधर्व रक्षसां डाकिनी शाकिनी स्कंद कूष्मांडानां च नाशिनीं महारौद्रीं महाशक्तिं सद्यः प्रत्ययकारिणीं गोपनीयं प्रयतनेन सर्वस्वं पार्वतीपतेः तामहं ते प्रवक्ष्यामि सावधानमनः शृणु एकाह्निकं द्यनिकं चतुर्थिकार्धमासिकं द्वैमासिकं त्रैमासिकं तथा चतुर्मासिकं पांचमासिकं षण्मासिकं वातिकपैत्तिकज्वरं श्लेष्पिकं सात्रिपातिकं तथैव सततज्वरं मुहूर्तैकं पैत्तिकं शीतज्वरं विषमज्वरं द्व्यन्निकं त्र्यनिकं चैव ज्वरमेकाह्निकं तथा क्षिप्रं नाशयेते नित्यं स्मरणादपराजिता यतैवागतं पापं तत्रैव प्रतिगच्छतु अमोघेशा महाविद्या वैष्णवे चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठता सदा एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा त्रिषु लोकेषु विद्यते तमोगुणमयी साक्ष्य द्रौद्री शक्तिरियं मता कृतान्तोऽपि यतो भीतः पादमूले व्यवस्थितः मूलाधारेण सेदेतां रात्रावेनं च संस्मरेत् नीलजीमूतसङ्काशां तडितकपिलकेशिकाम् उद्यदादित्यसङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतीं व्याघ्रचर्मपरिधानां किङ्किणीजालमण्डितां धावन्तीं गगनस्यान्तः पादुकाहितपादकां दष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्यात्तवक्त्रां ललज्जिह्वां भ्रिकुटीकुटिलालकां स्वभक्तद्वेषिणां रक्तं पिबन्तीं पानपात्रतः सप्तधातून् शोषयन्तीं क्रूरदृष्ट्या विलोकनात् त्रिशूलेन च तज्जिह्वां कीलयन्तीं मुहुर्मुहुः पाशेन बद्ध्वा तं साध मानवन्तीं तदन्तिके अर्धरात्रस्य समये देवीं ध्यायेन महाबलां यस्य यस्य वदेन्नाम जपेन मन्त्रं निशान्तके तस्य तस्य तथावस्थां कुरुते सापि योगिनी ओं बले महाबले असिद्धदा साधनी स्वागेति अमोघां पठसिद्धां श्रीवैष्णवीं दुःस्वप्ने दुरारिष्टे च दुर्निमित्ते तथैव च व्यवहारे भवेत् सिद्धि पठेद्विघ्नोपशान्तये यदत्र पाठे जगदम्बिके मया विसर्गबिन्दुक्षरहीनमीडितं तदस्तु सम्पूर्णतमं प्रयान्तु मे सङ्कल्पसिद्धिस्तु सदैव जायतां तव तत्त्वं न जानामि कीदृशासि महेश्वरी यादृशासि महादेवी तादृशायै नमो नमः। श्रीशिवरक्षास्तोत्र श्रीगणेशाय नमः। विनियोगः ओम अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्रीसदाशिवो देवता अनुष्टुप् छन्दः श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां श्रुतिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधुः सर्वांगानि सदाशिवः
एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभरति यः कण्ठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्।